नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यक्तकेलाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च च नमो मेढुष्टमाय चेतुमते च नमो भस्माय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवेकाजिराय च नमः शीघ्र्याय च शैभ्याय च नमः पूर्व्याय च वस्वङ्ग्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च बगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय च नमः श्लोक्याय च अवधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आजुषेणाय च आसुरथाय च नमः शूराय च अवभिन्धते च नमो गर्विणे च वरोधिने च नमो बिल्मिने च कवचिने च नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यक्तकेलाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च जलभिष्टाय च नमो मेढुष्टमाय चेतुमते।